परम आशीष उपनिषद हरिओम श्री गणेशाय नमः श्री सरस्वते नमः श्री सद्गुरुवे नमः श्री मातृपितृभ्यां नमः हरिओम। अस्य श्री परम आशीष उपनिषद सच्चिष्याभ्यर्थिन सद्गुरु कहा अहम सद्गुरु उपदेशति तत् त्वम् असि सच्चिष्यवगन्तुं प्रयतते तत् त्वम् असि कहा परमं तत्त्वम् अहमस्मि सच्चिष्य अनुभवति अहमात्मा अहम ब्रह्मास्मि सद्गुरु अनुभवति अवगच्छति यत् शिष्यम् अग्रिमस्तरं प्रति नेतव्यं सद्गुरु उत्साहति अग्रेसर अध्ययनम् अभ्यासं च प्रतिक्षणं सच्चिष्य सत्याशीष नेति न इति न इति सद्गुरु अनुगृहीत अग्रेसर यद्यपि अध्ययन एवं अभ्यासात् परम अस्ति सच्चिष्य साधयति प्रज्ञानं ब्रह्म सर्वत्र ब्रह्मन् सर्वत्र भगवन् अयमात्मा ब्रह्मन् परमात्मा ब्रह्मन् सोहम् सह अहम् निश्चितः ओम ओम एकाक्षरम् ब्रह्म अकारतु ब्रह्मदेवस्य सुजननम् एवं सृष्टिः उकारतु विष्णुस्य परिपालनम् च मकारतु महेश सर्वस्य नाशयति एतत् चक्रम् शाश्वतम् गच्छति परि ओम एकाक्षरम् ब्रह्म ओम एतानि सर्वाणि एकस्मिन् स्थाने चित्रयति ओम एवं सृष्टि स्थितिलय एकस्मिन् समये सर्वत्र स्थिते परिदृश्यति ओम सर्वत्र भूत्वा ओम सर्वत्र स्थिते सः अहम् निश्चितः युगे युगे एतत् सद्गुरु सच्चिष्यस्य संभाषणम् एवं अध्यापनम् एवं अध्ययनम् च एतत् शिक्षा परमात्परम् एतत् शिक्षा जीवनस्य सार एतत् शिक्षा मानवताम् एकत्र स्थापयितुम् एतत् शिक्षा एवं यदि वयं शारीरिक बौद्धिक भावनात्मक आध्यात्मिक स्तरस्य ततः परम् च प्रत्येकस्य मानवस्य व्यक्तित्वं विकसयामः तर्हि केवलं वयं पृथिव्यः परं गन्तुं शक्नुमः यथा शीघ्रं तत् साधयाम येन मानवसभ्यता सदा जीवति इदं शिक्षण अध्ययनमेव अध्यापनम् एव मानवतां चंद्रम मंगलम अनंत ब्रह्मांडम अनंत आयामी अनंत स्वर्गपिंडम तथा परम च नेतुम अर्हति एतेन अस्माकं स्वकीया मानव सभ्यता अनंत ब्रह्मांडेषु विद्यमानानां अनंतानां एतादृशानां सभ्यतानां मध्ये एकः उत्तरदायी सभ्यता भविष्यति सोहम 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 ओम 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 कहा हम तत्त्वमसि कहा परम तत्त्वम अहमस्मि अहमात्मा अहम ब्रह्मास्मि प्रज्ञानं ब्रह्मं सर्वत्र ब्रह्मं सोहम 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 हरिओम तत्सत इति श्री परम आशीष उपनिषदः समाप्तः हरिओम तत्सत हरिओम तत्सत हरिओम तत्सत ओम तत्सत ब्रह्मार्पणमस्तु।